वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणं तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधितमस्तु विद्विषावहै। ॐ शान्तः शान्तः शान्तिः। अल्पाक्षरम् असन्दिग्धम् अल्पाक्षरमसन्दिग्धम् सारवत् विश्वतो मुखम् सारवद्विश्वतोमुखम् अस्तोभम् अनवद्यम् च अस्तोभम् अनवद्यम् च सूत्रम् सूत्रविदो विदुः सूत्रम् सूत्रविदो विदुः प्रत्ययाः शिवसूत्राणि प्रत्ययाः शिवसूत्राणि आदेशागमस्तथा आदेशागमस्तथा धातुपाठो गणपाठः धातुपाठो गणपाठः उपदेशाः प्रकीर्तिताः उपदेशाः प्रकीर्तिताः भूवादयो धातवः भूवादयो धातवः सनाद्यन्ता धातवः सनाद्यन्ता धातवः धात्वादेशे सहसः धात्वादेशः नोणः नोनः इदितोऽनुं धातोः इदितोऽनुं धातोः ऋतयुद्धातोः कृतयुद्धातोः उपधायाश्च उपधायाश्च उदोष्ट्यपूर्वस्य उदोष्ट्यपूर्वस्य ऋवोर्पधाया दीर्घइकः ऋवोरुपधाय दीर्घइकः हलि च हलि च उपधायां च उपधायां च प्रत्ययः प्रत्ययः परश्च परश्च आद्युदात्तश्च आद्युदात्तश्च धातोरेकाचो हलादे क्रियाः समभिहारे यङ् धातोरेकाचो हलादे क्रिया समभिहारे यम् धातोः लस्य तिप्तश्झि सिप्तस्थ विप्पस्मस्त आतां च थास् आतां द्वम् इट् वहि मगिङ्
दीप्तस्जिप्तस्थामि प्रसासाभ्यं युर्महि महिम् तिंशित् सार्वधातुकम् किंचित् सार्वधातुकम् आर्धधातुकम् शेषः आर्धधातुकम् शेषः लिट्ष वृक्ष च लिङाशिषि लिङ्गाशिषु लः परस्मैपदम् लः परस्मैपदम् तङानावात्मनेपदम् तनानावात्मनेपदम् तिङस्त्रीणि त्रीणि प्रथममध्यमोत्तमाः लिङ्गस्त्रीणि प्रथममध्यमोत्तमाः तान् एकवचन द्विवचन बहुवचनान् एकशः तान्येकवचनं बहुवचनान्येकशः बहुषु बहुवचनम् बहुषु बहुवचनम् एकयो द्विवचनैकवचने वैकयोर्द्विवचनैकवचने विभक्तिश्च विभक्तिश्च युष्मद्युपपदे समानाधिकरणे स्थानिन्यपि मध्यमः युष्माद्युपपदे समानाधिकरणे स्थानिन्यपि अस्मद्युक्तमः अस्मद्युक्तमः शेषे प्रथमः शेषे प्रथमः अनुदातङितः आत्मनेपदम् अनुदातङितः आत्मनेपदम् भावकर्मणोः भावकर्मणोः पूर्ववत्सनः पूर्ववत्सनः आम् प्रत्ययवत्कृञोऽनुप्रयोगस्य सम्प्रत्ययोऽनुप्रयोगस्य स्वरितङितकर्तृभिप्राये क्रियाफले स्वरितकर्तृभिप्राये क्रियाफले मिचश्च णिचश्च शेषात् कर्तरि परस्मैपदम् शेषात्कर्तरीपरस्मैपदम् लः कर्मणि च भावे च कर्मकेभ्यः कर्मणि च भावे च कर्मकेभ्यः वर्तमाने लट् वर्तमाने लट् अनद्यतने लङ् नद्यतने लङ् छन्दसि लिट् छन्दसि लिट् परोक्षे लिट् परोक्षे लिट् लट् स्मे लट् स्मे अपरोक्षे च परोक्षे च लृट् शेषे च ऋतुशेषे च अनद्यतने लुट् नद्यतने लुट् लुङ् लुङ् माङ्हि लुङ् माङ् नमाङ् योगे योगे स्मोत्तरे लङ् च स्मोत्तरे च लिङ् निमित्ते क्रिया लिङ् निमित्ते लङ् क्रियातिपत्तौ निमित्ते क्रियातिपत्तौ हेतु हेतुमथोर्लिङ् हेतुमथोर्लिङ् भूते च इच्छार्थेषु लिङ् लोटौ इच्छार्थेषु लिङ् लोटौ समानकर्तृकेषु तुमुन् समानकर्तृकेषु तुमुन् लिङ् च लिङ् तेभ्यो विभाषा वर्तमाने इच्छार्थेभ्यो विभाषावर्तमाने लोट् च प्रैष्यतिसर्गप्राप्तकालेषु कृत्याश्च अतिसर्गप्राप्तकालेषु कृत्याश्च अर्घे कृत्य तृचश्च अर्हे कृत्य तृचश्च कृत्याः
कृत्याश्च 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 शकीलिङ् च शकीलिं च आशिषिलिङ् लोटौ आशिषीलोटौ लिङ्गर्थे लेट् लिङ्गर्थे कर्तरिषम् आरभ्य सार्वधातु के प्रत्यय परे अंगस्य गण विकरणः इत्यादि प्रक्रिया. Up to this, definitions, all technical. परिभाषा. किं दृष्टवन्तः ह्यः? आत्मनि पद परस्मैपद विषये धातोः प्रत्ययाः भवन्ति. आत्मनेपद प्रत्ययाः परस्मैपद प्रत्ययाः. तत्र तस्मिन् विषये के नियमाः सन्ति इति. कस्मात् धातोः आत्मनेपद प्रत्ययाः, कस्मात् धातोः परस्मैपद प्रत्ययाः इति दृष्टवन्तः. तत्र पञ्च मुख्य सूत्राणि सन्ति. अनुदातङ्गितः आत्मनेपदं तत्तु वयं जानीमः किल. आम्, अनुदातङ्गितः आत्मनेपदं. तत्र आत्मनेपद विषये आत्मनेपद धातोः आत्मनेपद प्रत्ययाः भवन्ति इति. यत्र आत्मनेपदे अधिकारे बहूनि सूत्राणि सन्ति. तेषु सूत्रेषु पञ्च सूत्राणि मुख्यसूत्राणि. भावकर्मणोः इति एकं सूत्रं, मुख्यसूत्रं. तत्र दृष्टवन्तः भावे प्रयोगे तथा कर्मणि प्रयोगे. भावे प्रयोगे इत्युक्ते अकर्मक धातोः कर्मणि प्रयोगः. कर्म न विद्यते अकर्मक धातोः किल. अकर्मक धातोः भावे प्रयोगः एव अस्ति. कर्मणि प्रयोगः न, कर्मणि प्रयोगः नास्ति, भवितुं न अर्हति कर्म अभावत्वात्. अतः भावे प्रयोगः इत्युक्ते तत्तु अकर्मक धातोः कर्मणि इत्युक्ते तत्तु सकर्मक धातोः. स्वभावकर्मणोः कर्मणि प्रयोगे वा भावे प्रयोगे वा. सकर्मक अपि भावे प्रयोगे भवति. कर्म अविवक्षायां यद्यपि धातुः सकर्मक धातुः भवति तथापि कर्म अविवक्षायां भावे प्रयोगः. किन्तु अकर्मक धातुः कदापि कर्मणि प्रयोगे न भवति किल. आम्, yes or no? Yes. Confused? Understand, right? Yes. सकर्मक धातुः भावे प्रयोगे भवितुम् अर्हति. भावे प्रयोगः भवति. सकर्मक धातुः. अकर्मक तु भावे प्रयोगे भवति, कर्मणि प्रयोगे न भवति. तस्य कर्मणि प्रयोगः न भवति कर्म अभावत्वात्. सकर्मक धातुः भावे प्रयोगे वा कर्मणि प्रयोगे वा. अकर्मक धातुः भावे प्रयोगे एव भवति. सकर्मक धातुः भावे प्रयोगे वा कर्मणि प्रयोगे वा भवति. कर्म अविवक्षायां भावे प्रयोगः, कर्म विवक्षायां कर्मणि प्रयोगः सकर्मक धातोः. किन्तु अकर्मक धातोः भावे प्रयोगः एव. एतदेव अन्य सूत्रे उक्तं. लः कर्मणि च अकर्मकेभ्यः. अत्र भावकर्मणोः इति प्रथमं मुख्यसूत्रमस्ति. द्वितीयसूत्रमस्ति पूर्ववत्सनः. आत्मनेपदाधिकारे द्वितीयमुख्यसूत्रं पूर्ववत्सनः. सनन्तविषये यः धातुः पूर्वम् आत्मनेपदी भवति तत् सनादिप्रत्यान्तादपि आत्मनेपदे पदप्रत्ययाः एव भवन्ति इति सूत्रस्य अर्थः. आम् प्रत्ययवत् कृञ्योन प्रयोगस्य इत्युक्ते अनुप्रयोगे लिट् तद्विषये कृ धातोः अनुप्रयोगे लिट् यदा भवति तद्धातुः तु आत्मनेपदे प्रत्ययाः भवन्ति इत्यर्थः. तत् वयम् अनन्तरं पश्यामः अनुप्रयोगे लिट् इति. आत्मने प्रयोग
आत्मनेपद प्रत्ययः कृङ् धातोः भवति अनुप्रयोगे लिट्। यदि धातुः आत्मनेपद प्रत्यय स्वीकरणे धातोः योग्यता अस्ति तर्हि स्वरितः ङितः कर्तृभिप्राय क्रियापले एतदविदिष्टं। यदि धातुः न तु अनुदात धातुः किन्तु स्वरितः अथवा ङित् धातुः कर्तृभिप्राय क्रियापले, यदि क्रियापलं कर्तुः कर्तारं प्रति, यदि क्रियायाः फलं कर्तारं प्रति गच्छति कर्तुः कर्तृ अभिप्राये कर्तृभिप्राये, तर्हि धातोः आत्मनेपदप्रत्ययः भवन्ति। यद्यपि धातुः न तो अनुदात धातुः न तो ङित् धातुः स्वरितः ङितः स्वरितः ङितः स्वरितेत्त धातुः अथवा ङित् धातुः भवतु, तेभ्यः कर्तृभिप्राय क्रियापले कर्तृगामिनी क्रियापले यदि क्रियाफलं कर्तारं प्रति कर्ता इच्छति क्रियाफलं, तर्हि धातोः आत्मनेपदप्रत्ययः भवन्ति। परगामिनी क्रियापले न तु कर्तृभिप्राये परगामिनी परार्थे, तर्हि परस्मैपदप्रत्ययः भवन्ति इति। एतदेव भाषायाम् उभयपदी इति भाषायामेव एतदेव उक्तमस्ति। यद्यपि उभयपदी इति पाणिनीयसूत्रपाठे कापि संज्ञा नास्ति, तथापि भाषायाम् उभयपदी धातोः परस्मैपदप्रत्ययः वा अथवा आत्मनेपदप्रत्ययः भवन्ति इति भाषायाम् उभयपदी इति धातोः इति भाषायां संज्ञा अस्ति, न तु सूत्रेषु उभयपदी इति कापि संज्ञा नास्ति। निचश्च इति अन्य सूत्रमपि अस्ति। निजन्त धातोः निजन्त अपि धातोः भवति। केन सूत्रेण निचश्च धातुः निजन्तः अपि धातुः भवति? सनाद्यन्ताः धातवः इति सूत्रेण निजन्त निष्प्रत्यान्त धातुः निष्प्रत्यान्तः अपि धातुः भवति। निजन्त धातोः अपि कर्तृभिप्राये क्रियाफले आत्मनेपदप्रत्ययः भवन्ति। तदेव उक्तम् अस्ति 1374 निचश्च इति। इदानीम् अनुदात ङितः आत्मनेपदम् अस्य सूत्रम् यद्यपि पूर्वं दृष्टम्, अतः पदच्छेदं कृत्वा कः अनुवृत्तिः सूत्रप्रभेदः सम्पूर्णसूत्रं सूत्रवृत्तिः उदाहरणं सर्वाणि पश्यामः। अनुदात ङित आत्मनेपदं सन्धिविच्छेदं कृत्वा अनुदात ङितः ङितः इति विसर्गः भवति। अनुदात ङितः अनुदातः च ङित् च अनुदात ङितः। अनुदात इत्युक्ते स्वरः कस्य? इत् वर्णस्य इत् वर्णस्य स्वरः। कस्य स्वरः भवति? स्वरस्य एव स्वरः भवति। अनुदात उदात स्वरित इति, न तु व्यञ्जनानाम् अक्षराणामेव स्वराणामेव स्वरः भवितुम् अर्हति। अनुदातः इति यस्य इत् वर्णस्य स्वरः अनुदातः भवति, यस्य इत् वर्णस्य स्वरः यस्मिन् धातो विद्यमानस्य इत् वर्णस्य अनुदातस्वरः भवति, सः धातुः आत्मनेपदी धातुः भवति। यस्मिन् धातौ इत् वर्णस्य स्वरः अनुदातः भवति, सः धातुः आत्मनेपदी भवति। अथवा यस्मिन् धातौ ङित् नकारः इत् रूपेण अनुबन्धः नकारस्य अनुबन्धः अस्ति। अनुबन्धः इत्युक्ते पैकिंग लेटर मार्किंग लेटर इत् वर्णः इत्यर्थः। तर्हि धातोः संज्ञा
धातोः आत्मनेपदी इति संज्ञा। धातोः आत्मनेपदप्रत्ययः भवन्ति इति तदेव अस्माभिः आत्मनेपदी इति उक्तम्। आत्मनेपदी इति धातोः अपि कापि संज्ञा नास्ति। कुत्र अस्ति? आत्मनेपदी इति संज्ञा अस्ति वा? आत्मनेपदी परस्मैपदी न। येषां धातूनां परस्मैपदप्रत्ययः भवन्ति ते धातवः परस्मैपदी पदिनः इति कथ्यन्ते। येषां धातूनाम् आत्मनेपदप्रत्ययः भवन्ति ते धातवः आत्मनेपदीनः इति कथ्यन्ते। आत्मनेपदी परस्मैपदी इति संज्ञा अस्ति वा? नास्ति। अत्रापि आत्मनेपदम् इति अस्ति, किन्तु आत्मनेपद इत्युक्ते किम्? आत्मनेपद तु प्रत्ययस्य संज्ञा। तङ्गानो आत्मनेपदं लः परस्मैपदम् इति प्रत्ययस्य संज्ञा एव। प्रत्ययानां संज्ञा परस्मैपदसंज्ञा आत्मनेपदसंज्ञा, न तु धातोः किल। धातोः संज्ञा वा? धातुः तु परस्मैपदी वा आत्मनेपदी वा, तत्र परस्मैपदी आत्मनेपदी इति सूत्रपाठे कापि संज्ञा नास्ति एव। कुत्र अस्ति? आत्मनेपदम्। आत्मनेपदे इत्युक्ते किं? लः परस्मैपदं तङ्गानो आत्मनेपदं, तङ्गानो आत्मनेपदम्, आत्मनेपदम् इति प्रत्ययानां संज्ञा। येभ्यः धातुभ्यः आत्मनेपदप्रत्ययः भवन्ति ते धातवः परस्मैपदिनः भवन्ति। परस्मैपदी इति वयं वयं वदामः, अस्माभिः उच्यते आत्मनेपदी धातुः इति, परस्मैपदी धातुः इति। किन्तु संज्ञा नास्ति। आत्मनेपदी परस्मैपदी इति संज्ञा नास्ति अत्र। अनन्त्यं यत् अनन्तरम् आत्मने अनुदात ङितः। ङित् अपि दृष्टं। यस्मिन् धातौ नकारः इतरूपेण अनुबन्धरूपेण वर्तते, सः धातुः अपि तेभ्यः धातुभ्यः अपि आत्मनेपदप्रत्ययः भवन्ति इति। अत्र एतदपि न तु संज्ञासूत्रं, न तु संज्ञासूत्रं, संज्ञासूत्रं न भवति अत्र, न तु संज्ञासूत्रम्। आत्मनेपदप्रत्ययः भवन्ति इत्येव। अनुदातङितः इति पदच्छेदं कृत्वा अनुदातङितः पञ्चमी एकवचनं, प्रातिपदिकं भवति मरुच्छब्दवत् अनुदातङित्। अनुदातङित्, अनुदातश्च ङिच्च इति अनुदातङित् इति समासः। किन्तु अनुदातङितौ किन्तु समाहार वक्तुं शक्यते, समाहारः समासः, अतः एव एकवचनम्। आत्मनेपदम्, आत्मनेपदम् इत्युक्ते लः तङ्गानो आत्मनेपदम् तेन तातां च तासातां महिमहि ते। अनुवृत्तिः अस्ति उपदेशे। उपदेशे इत्युक्ते किं? धातुपाठे। धातुपाठे ये धातवः उक्ताः सन्ति तेभ्यः आत्मनेपदप्रत्ययः भवन्ति। कदा? यदि धातुः यदि धातुषु यदि धातौ अनुदात इत् वर्णः अस्ति अथवा ङित् वर्णः अस्ति तर्हि तदेव अनुदातङितः इति उक्तमस्ति। अनुदातङितः आत्मनेपदम्। उपदेशे इति उपदेश धातवः इत्युक्ते औपदेशिकधातवः इत्युक्ते धातुपाठे ये धातवः पठिताः सन्ति तेभ्यः, न तु आतिदेशिक, न तु सनाद्यन्त इत्यादि किल। उपदेशे अनुदात्तेतः, अनुदातः इतः, अनुदात इत्युक्ते इत् वर्णः तत्र। अनुदात्तेतः ये धातवः ङितश्च अपि ये धातवः तेभ्यः एव आत्मनेपदं भवति। आत्मनेपदं भवति इत्युक्ते किम्? आत्मनेपदप्रत्ययः भवन्ति इत्यर्थः। न अन्येभ्यः धातुभ्यः। अन्येभ्यः धातुभ्यः आत्मनेपदप्रत्ययः न भवन्ति। तर्हि के प्रत्ययाः भवन्ति अन्येभ्यः धातुभ्यः? परस्मैपदप्रत्ययाः। यदि अनुदातः न
नो चेत् अनुदातः नो चेत् स्वरितः वा उदातः वा तर्हि धातोः परस्मैपदप्रत्ययाः भवन्ति। यस्मिन् धातु ञकारः अथवा एतदेव सूत्रार्थः अथवा अनुदातस्वरः इत्संज्ञकः अस्ति तस्मात् धातोः आत्मनेपदस्य प्रत्ययः भवन्ति। एतदेव सूत्रस्य अर्थः अनुदातञ्यतः आत्मनेपदम्। आत्मनेपदप्रत्ययाः आर् एडेड् आफ्टर् धातु चेस् अनुदात इत् इत्युक्ते अनुदातस्वरः तु स्वरस्य एव अचः एव भवितुमर्हति अच्वर्णस्य एव अतः अनुदात इत् अथवा नकारः इति रूपेण वर्तते धातु तर्हि आत्मनेपदप्रत्ययः इति उदाहरणम् उक्तमस्ति। अत्र दतिबादिप्रत्ययस् by the sutram lasya 3477 and by let shatrishanacho generally specify the dhatu to be added after the dhatu. But this sutram brings an order as to when to atmanepada endings should be added. What does it say? What does lasya says? Lasya iti yukte lasya lakarasya sthane tik pratyayah adesha rupena bhavanti. सिप्तशी सिप्तस्य विपस् लटः अपि लटः शत्रुशानचौ अत्रापि किन्तु this sutra brings in what pratyaya will come after the dhatu. That's important, right? He said tip pratyas will come. Tip pratyaya means 9 plus 9 18 pratyas are there which will come after the dhatu. So that is what the sutra does. Brings an order as to when Atmanepada endings must be added. Atmanepada pratyaya endings means pratyaya. When Atmanepada pratyaya to be added to the dhatu. Okay. Lasya iti lakarasya sthane tip pratyayaha bhavanti. Lasya 3477. Then 3478 is tip tasdi siptasa vipasmas. Now when which pratyaya will come? परस्मै पद प्रत्ययः आत्मनेपद प्रत्ययः इति प्रत्ययस्य प्रकारः द्विविधः अस्ति। द्विविधम् आत्मनेपद प्रत्ययः परस्मैपद प्रत्ययः इति प्रत्ययस्य भेदः अस्ति। प्रत्ययानां भेदः अस्ति। कीदृशः प्रत्ययः धातोः भवन्ति अत्र तस्मिन् विषये नियमः उक्तः अस्ति अत्र आत्मनेपदप्रत्ययाः धातोः भवन्ति तदा अनुदात नितः केभ्यः धातुभ्यः इति उक्तम् अस्ति। अनुदात नितः धातोः. The sutra brings in order when Atmanepada endings must be added. Only Atmanepada endings. What about Parasmipadi? Sheshaha, Sheshat, Parasmaipadam bhavati. If you specify one, the other thing is understood. Other things not required to be told. Sheshaha. Uktat anyaha Sheshaha. Yes. Uktat anyaha. Ataha Atmanepada niyamasya Atmanepada niyamasya uktatvat. यत् न उक्तं तत् शेषः भवति. शेषात् परस्मैपदप्रत्ययः भवति धातुभ्यः इति. That is why highlight is Atmanepada when should be added, that must be known. Knowing which we know when परस्मैपदप्रत्ययः should be added. Simple. Yeah. एतत् सूत्रं लटः शत्रुचानचौ वयं न तत्रापि शत्रुप्रत्ययः कदा भवति, चानच् प्रत्ययः कदा भवति इति वक्तव्यं किल. लटः
Shatra Shanachau. Shatra Shanajiti. Present participle. Dhatoho Bhavati. Lataha Shatra Shanachau. Shatra Pratyaya Kasmat Dhatoho Paraha Bhavati. Shanach Pratyaya Kasmat Dhatoho. Iti Vaktavyam Kila. Iti Vaktavyam. Right? See, when Shatra Pratyaya should be added to a dhatu. When Shanach Pratyaya should be added to a dhatu. But what is the rule? How do you say Shatra Pratyaya added to Parasmapadi dhatu? We know, right? Shatra Pratyaya Parasmapadi dhatoho. Parasmapadinaha dhatoho paraha bhavati. What is the basis? Shanach Pratyaya Atmanepadinaha dhatoho paraha bhavati. What is the basis? Basis is this sutra. This sutra says, Anudatangitaha Atmanepadam. Atmanepadam, it means Tangano Atmanepadam. So Tangano Ana is there. So Ana part is taken out by Atmanepada. Left out is Shatra. Cheshat Karatari, then Shatra also Parasmapada. That is the connection. Understand? Follow? No? Yes. Shatra and Shanach both are added in the sense of Lataha, that is present participle. Shatra, Shanach Pratyaya as a name, what sanya it has got? Parasmapada. Yes or no? Tangano Atmanepadam. Tangano Atmanepadam Sutrena, Shanach Pratyasya sanya. What? What sanya? Atmanepadam. Atmanepadam. What about Shatra? Sheshat. Shatra is Laha Parasmai Padam. Already it is said, everything is Parasmai Padam. In that Shanach is excluded. The Shatra is then This Parasmai Padam. Shatra, but this Shatra and Shanach comes in Lataha, Shatra Shanach Prathama. Apratama Samanadikarane. Yes. What's the doubt? No, doubt is not clear, but I explained what it is. What is the doubt? See, Shanach is what is the sanya of Shanach? Tell me, Parasmai Padava, Atmane Padava. Parasmai Pada Pratyaya, Atmane Pada Pratyaya. Shanach. Tangano Atmane Padam. Iti Sutrena. Shanach Pratyasya Atmane Pada Sanya Bhavati. Right? The question comes, when do you add Atmane Pada Pratyaya to the dhatu? We need to know, right? When do you add Shanach Pratyaya? Shanach being an Atmane Pada Pratyaya, like a tang, ta tamya, ta sa tamdam, it vahi mahing. When do you add Shanach Pratyaya to a dhatu? When dhatu is Anudatangitaha. So this sutra, these two sutras just generally specified, doesn't specify what dhatu, right? Generally, it doesn't specify, it specifically specify. So this sutra only brings in an order when Atmane Pada Pratyaya should be added to a dhatu. This sutra just says, even Lasya also just says, Lasya iti, nakarasya sthane, Tivari Pratyaha Adeshaha Bhavanti iti. Lataka Shatra Shanacho, Shatra Shanach, Pratyao Bhavataha Dhatoho. Kepyah Dhatubhyaha. That you have to tell, right? This sutra tells that, brings in that order. By saying Anudatangitaha Atmane Padam, Atmane Pada is a sanya not only for tongue, it's also for Shanach. Therefore, Shanach Pratyaya should be added to Atmane Padi Dhatu, and Shatra Pratyaya should be added to Parasmai Padi Dhatu. Now it is falls in place. Yes or no? Yeah, but how can we say that in this Tanavadmane Padam the Shanach is there? Come on, sir.
तत्तु पूर्वं चर्चा कृतम् एव that already चर्चा कृता पूर्वम् already discussed topic. The topic is already discussed topic. You are asking question which is already before many classes it has gone. Anyway, nothing wrong in asking. I'm just telling. It is not something new. Already we discussed. What is the tangano? Tang ana. Ana it is padena shanach as well as kanach. Yes. All those pratyas are understood. Class 149. Tang ana gets the atmane pada sanya. Ana iti kim? Ana iti anubandha apanayane. Anubandha apanantaram. Anubandha is shanach. We have shakara is italetta, chakara italetta. Remove that. Ana in the content. Similarly, kanach. Ana iti shanach kanachoho grahanam we have seen. By the word ana, shanach and kanach are to be understood. Right? Oh, okay. I didn't remember this, sir. This is what it is. This is a different file, but we have seen in our other file. So, ana, the word in the sutra. What is ana then? What does the sutra mean then? What is tangano then? If ana is, if you don't know, then what is tangano? Question comes. Tang we know. What about ano then? Ana is, this is what ana. Shanach, kanach. Shanach pratyasya api atmanepada sanya, kanach pratyasya api atmanepada sanya. Lataha shatra shanacho, shanach pratyah bhavati dhatoho. Kasmai dhatoho, kasma dhatoho iti prashnaha. Tadeva anudatangitah atmanepadam iti sutrena tasya vidhi kada shanach pratyah dhatoho bhavati iti uktam asti. When do you add shanach pratyah to the dhatu? It is made clear that by the sutra anudatangitah atmanepadam. Atmanepadam, it is there in the sutra. So this atmanepada referring to the sanya tang and ana. Ana referring to shanach as well as kanach. Yes. Shanach is the lataha shatra shanacho, present participle pratyaya. This sutra lataha shatra shanacho, but doesn't specify what dhatu shanach pratyaya should be added or shatra pratyaya should be added. If anudatangitah atmanepadam is not there, then we will have problem. Only lataha shatra shanacho is there, then question comes. Shatra pratyaya to which dhatu? Shanat pratyaya to which dhatu? To be added. Question comes. If the sutra is not there, that is why the sutra brings in an order as to when atmanepada endings, that is shanach pratyaya kada dhatoho paraha bhavati iti. Right? When it will come. Shatra is for parasmaipada and shanach for atmanepada. Yes. How shatra is parasmaipada? because we have laha parasmaipadam and sheshat kartari. No, sheshat kartari, not sheshat kartari. How does shatra pratyaya enjoys parasmaipada sanya? Laha parasmaipadam, because he's saying all pratyayas are exactly. Yes. Laha parasmaipadam sutrena shatra pratyasya parasmaipada sanya bhavati. Then tangano atmanepadam takes out a part of the pratyaya from that parasmaipada pratyaya and says it is atmanepada. Since it is in akararat eka sanya, both sanyas cannot be possible. Therefore, we have two different sanyas for two different things, right? Understand? Yes. Akadarat eka sanya, important, 141. Adhigara sutram asti akadarat eka sanya. Asmin adhigare sanya eka sanya eva bhavati. Parasmai pada sanya va atmane pada sanya va. Laha parasmaipadam iti uktam asti purvam. Anantaram tangano atmanepadam sutrena tang pratyasya parasmaipada sanya ana iti ukte shanach kanach
प्रत्ययोः संज्ञा भवति आत्मनेपद तर्हि शत्रु प्रत्ययस्य संज्ञा परस्मैपदः भवति परस्मैपदम् तिप्तश्चि सिप्तश्च मिप्तस्मस् प्रत्ययानां संज्ञा परस्मैपद संज्ञा भवति right fine संज्ञा is made but to which dhatu you will add that is made clear by this sutra only makes it right Yes. so don't confuse atmanepada I mean it is atmanepadi dhatu this is says when atmanepada pratyaya should be added to your dhatu when I means to what dhatus which dhatus that is what when I means okay to which dhatus you will add atmanepada pratyaya to which dhatus you will add parasmanepada pratyaya okay that should be made clear that should be an order that should be a rule this is a rule for that right Like what is one is clear for one we yeah. said which pratyaya is parasmapada, another is atmanepada. The pratyaya. that is sanya sutra Sanya Sutra and left. And then we are now specifying to which datus these pratyayas yes will be in order. will be ordered yes Okay. प्रत्ययः परः भवति fine कीदृशः प्रत्ययः केभ्यः धातुभ्यः भवति right you should know or not we have a car and we have a shakata cart we have a car and we have a shakata petrol is there to which one you will put to the horse or to the car horse is there to which one you will tie to the car or to the cart to be specified petrol is parasmanepada sanya horse is atmanepada so put the horse before the car put the petrol in the car simple same thing what is the big deal right okay that's it is it clear Clear. yes I'll give another joke I'll give another example maybe a little what is say four people are there okay among them two are men another two are women now marriage has to happen whom will marry whom this man will marry this woman that man will marry that woman not the other way simple to what to whom you will marry of course in modern days we cannot say that okay man can marry woman can marry woman also possible that is why I said Yes. so that's what it does this right okay udaharanam my udaharanam like that to make people understand okay as dhatu as is as यास्ते मनसा स्मरन् गीतायामपि अस्ति आस् धातुः आत्मनेपदी धातुः अनुदात अत्र आस् इति आकारस्य अनुदात क्षम्यताम् अकारस्य इत् वर्ण अकारस्य अनुदातस्वरः अस्ति तेभ्यः आत्मनेपद प्रत्ययः भवति आस्ते आस्ते आसाते आसते वस् इति अन्य धातुः तत्रापि वसा इति अनुदात इत् धातुः तत्रापि धातोः परः परस्मैपद प्रत्ययाः भवन्ति किल वस निवासे आच्छादने क्षम्यताम् आच्छादने येध वृद्धौ अत्रापि अनुदात इत् वर्णः अस्ति अतः अनुदातगित आत्मनेपदं सूत्रेण आत्मनेपद प्रत्ययः भवति शूम् अत्र एतानि उदाहरणानि अनुदात इत् वर्ण इत् अनुदात अनुबन्ध अनुदात अनुबन्ध
धातवः त्रीणि उदाहरणानि शूङ् शिङ् इति ङित् धातवः ङित् धातवः अत्र एतत् द्वयं धातु अत्र उदाहरणद्वयं शूङ् शिङ् इति अत्र ङीत् ङित् ङित् धातवः शूङ् इति ङकारः इत् वर्णः शिङ् अत्रापि नकारः इत् वर्णः अल् वर्णः अलन्त्यम् इति सूत्रेण इत् संज्ञा अतः लोपः भवति ङित् वर्णः अस्ति धातोः शूङ् इति औपदेशिकरूपं तत्र ङित् वर्णः अस्ति पैकिंग लेटर इज देयर अत्रापि शिङ् इति नकारः अनुबन्धरूपेण वर्तते अतः अनुदातङित आत्मनेपदं सूत्रेण ङित्वा धातोः परस्मैपद प्रत्ययः भवति सूते प्रत्ययः परश्च सूत्रेण धातोः परः कीदृशः प्रत्ययः भवति ङित्वात् आत्मनेपद प्रत्ययः सूते इति प्रथमपुरुष एकवचनरूपम् तद्वदेव शेते शेते शयाते शेरते इति रूपम् शेते शयाते शेरते शूङ् इति कुत्र अस्ति कस्मिन् चिन्तयामि एतदपि प्रथमगणे वर्तते शूङ् इति अदादिगणे क्षम्यताम् अदादिगणे सूते सुवाते सुवते इति धातोः रूपं सूते सुवाते सुवते एते सर्वे लट्लकार लट्लकार प्रथम पुरुषे वर्तते आस्ते अस्ते एदते सूते आस्ते आसाते आसते तद्वदेव अन्यपुरुषेषु वचनेषु अपि अत्र उदाहरणार्थं लट्लकारे दत्तः अस्ति लङ्लकारे न दत्तः अत्र लङ्लकारे अपि आत्मनेपदी लट्लकारे आत्मनेपद लङ्लकारे अपि आत्मनेपद सर्वेषु लकारेषु एव आत्मनेपद प्रत्ययः एव भवति यदि धातुः आत्मनेपदी भवति तर्हि सर्वेषु लकारेषु आर्धधातुक लकारविषयेषु अपि आत्मनेपदी एव भवति ओके अत्र धातोः यत् वर्ण ज्ञानेन यदि यत् कः इत् वर्णः इति वयं जानीमः तर्हि कीदृशप्रत्ययः धातुः भवति इति वक्तुं शक्यते कीदृशः प्रत्ययः धातोः परः भवति इति सुलभतया ज्ञातुं शक्यते इत् वर्णः औपदेशिकरूप धातोः औपदेशिकरूपम् औपदेशिकरूपज्ञानं भवति चेत् सुलभतया वक्तुं शक्यते कीदृशः प्रत्ययः धातोः परः भवति इति अत्र पञ्च उदाहरणमस्ति तेषु त्रीणि उदाहरणानि अनुदात उदाहरणम् उदाहरणद्वयं ङित् उदाहरणं ङित् अनुबन्ध उदाहरणं ङित् अनुबन्ध धातवः शूङ् शिङ् इति तेषु तेभ्यः परः आत्मनेपदप्रत्ययः भवति सूते शेते बहूनि उदाहरणानि सन्ति किन्तु शूङ् शिङ् चिन्तयामि आत्मनेपद अतः आत्मनेपदभाषाः इति धातुपाठे यदि पश्यामः चेत् बहवः धातवः सन्ति धातुपाठे अत्र धातुपाठे 375 एतत् पश्यतु धातुपाठे 375 आरभ्य पठनीयम् अनन्तरं पठामः परस्मैपदभाषाः अत्र पश्यतु अयादयः उदात्त अनुदात्तेतः इत्युक्ते किम् ऐ इति धातुभ्यः इति धातुः अयते अयेते अयेते इति अस्मात् आरभ्य अय वय पय मय चय इति अस्मात् धातोः आरभ्य अत्र ये धातवः उक्ताः सन्ति ते सर्वे अनुदात्तेतः धातवः अतः
अनुदात्तङ्गितः आत्मनेपदं सूत्रेण आत्मनेपद प्रत्ययः भवति तदेव आत्मनेपदिनः धातवः इति उक्तमस्ति सर्वे आत्मनेपदिनः एव अय वय पय मय शय तय नय दय आत्मनेपदे भाषाः इति उक्ताः सन्ति किल अय इति धातुः अकारः तु धातौ एकः अच्वर्णः अवश्यं भवति एव किन्तु अय इति अत्र कति अच्वर्णः अस्ति कति अच्वर्णाः सन्ति द्वौ अस्ति अकारः अस्ति अन्ते अपि अकारः अस्ति किन्तु अन्ते यः अकारः विद्यते सः तु अनुनासिकः अकारः तस्य स्वरः अनुदातः अतः अनुदात्तेत्तः धातुः अतः अनुदात्त इत् वर्णः अस्ति धातु अतः आत्मनेपद प्रत्ययः भवति तदेव उत्तम आत्मनेपदी इति धातुः आत्मनेपदी धातुः इति धातोः संज्ञा भाषायां धातोः संज्ञा अस्ति किन्तु सूत्रेषु नास्ति सूत्रेषु आत्मनेपद प्रत्ययः परस्मैपद प्रत्ययः इति एव संज्ञा अस्ति भाषायाम् आत्मनेपदी परस्मैपदी उभयपदी इति धातूनां संज्ञा अस्ति अनन्तरं भावकर्मणोः 1-3-13 एतदपि मुख्यसूत्रं भावकर्मणोः इति भावकर्मणोः सप्तमी भावविषये भावे प्रयोगे इत्यर्थः कर्मणि प्रयोगे इत्यर्थः भावे प्रयोगे कर्मणि प्रयोगे धातुभ्यः धातोः परः प्रत्ययः भवति कीदृशः प्रत्ययः अत्रापि आत्मनेपद प्रत्ययः भावकर्मणोः इत्युक्ते भावे प्रयोगे कर्मणि प्रयोगे च तदेव भावकर्मणोः इति भावे प्रयोगे कर्मणि प्रयोगे च धातोः परः आत्मनेपद प्रत्ययः भवन्ति यद्यपि धातुः परस्मैपदी भवति तथापि भावे प्रयोगे कर्मणि प्रयोगे आत्मनेपद प्रत्ययः एव भवन्ति तदेव अत्र उक्तं भावे कर्मणि कर्तरि प्रयोगे धातोः परस्मैपदी धातोः परस्मैपद प्रत्ययः भवन्ति कर्तरि प्रयोगे आत्मनेपदी धातोः परः आत्मनेपद प्रत्ययः भवन्ति कर्मणि भावे प्रयोगे कर्मणि प्रयोगे वा आत्मनेपदी धातोः परः आत्मनेपद प्रत्ययः परस्मैपदी धातोः परः आत्मनेपद प्रत्ययः एव भवन्ति धातुः परस्मैपदी अस्ति अतः कर्मणि प्रयोगे परस्मैप्रत्ययानां योजनं करणीयमिति न आत्मनेपद प्रत्ययः एव भवन्ति तदेव अत्र उक्तम् अस्ति भावे कर्मणि भावकर्मणयोः आत्मनेपद प्रत्ययः अतः एव पठ्यते इति अतः नो चेत् पठ्यते कथं भवति पठति एव पठ्यति एव भवति पठ्यते एव न तु पठ्यति पठति पठ्यते पठ्यति इति क्रियापदं नास्ति भाषायां नास्ति पठ्यते एव पठति पठ्यते न तु पठ्यति लकार which denotes a bhava इत्युक्ते धातु अर्थः एव प्रकटयति यः क्रियापदं केवलं क्रियार्थं क्रियायाः भाव इत्युक्ते क्रियार्थस्य एव प्रकटनं करोति अथवा कर्मणि प्रयोगे कर्म लकार इत्युक्ते क्रियापदेन भावः उच्यते वा अथवा कर्म अभिहितं भवति तर्हि धातोः परः आत्मनेपद प्रत्ययः भवन्ति लकार denotes a bhava or karma lakara denoting a bhava or karma means we have seen before the lakara can denote karta or karma or bhava remember karaka kriyapadam can denote karta or karma if karta and karma both are not there pure bhava means pure action patyate ta patyate means
कः पठ्यते केन पठ्यते पठ्यते जस्ट पठ्यते reading is done only pure action right Yes. that's bhava in fact this is used this in satyam jnanam anantam brahma satyam jnana what is jnanam there Jnapti Swarupaha Atma. Pure knowledge it is. Jnapti Swarupa. Bhava. Bhava te Jnanam. Jnanam, the word is derived from Dhatu, Jna Dhatu. Jna means to know. If Jna means to know, Satyam Jnanam when we say Sachit Atma, then Jna means Atma knows. How can Atma be a knower? If Atma is a knower, Atma is a Karta, then we have problem. Then you need to work for moksha because Atma is Karta. Then no problem. Already I have got Kartritvam. Atma is also Karta. So no moksha. Moksha. I mean, prasanga, aprasangaha. Moksha will not be there. Not required, in fact. No. This jnanam is just bhavarte. It is only jnapti swarupa, we say. The swarupa. Jnanam, knowledge. Consciousness. That's what we translate as consciousness in English. How the translation comes, you see. Satyam jnanam. Jnanam means knowledge. But when we say knowledge, we will have problem. Like because we have physics knowledge, chemistry knowledge, nuclear knowledge, that knowledge, this knowledge, so many knowledge, Sanskrit knowledge, French knowledge. So like that Atma knowledge. No, that is why instead of using the word knowledge, because we will get confused with the knowledge what we generally speak in. No, that's why we use the word consciousness. Consciousness. So jnana means consciousness, Atma consciousness. That is how the translation is done. I don't know whether translator knowing this they translate, but one who has first started, no, he must know, he must have known. That is why he has made a beautiful translation, consciousness. Jnana. Fine. Bhava karmanoho. Ramena grantah patyate. Kidrishah prayogah atra patiti sakarmaka dhatuhu atra karmasya. Sorry, Shmitam. Not karmasya. Karmanah vyakshayam कर्मणि प्रयोगः धातुः सकर्मक धातुः पठ्यते इति कर्मणि प्रयोगे क्रियापदेन कर्मणः अभिहितं भवति अतः कर्म प्रथमा विभक्तौ भवति ग्रन्थः पठ्यते केन रामेण कर्मणि प्रयोगः यद्यपि धातुः अत्र पट् धातुः परस्मैपदी भवति तथापि कर्मणि प्रयोगे भावकर्मणोः सूत्रेण आत्मनेपद प्रत्ययः भवति धातोः परः भावे प्रयोगे तत्र अस्यते इति अकर्मक धातुः उदाहरणरूपेण दत्तम् अस्ति अस्यते लाफिंग इज डन रामेण न तु रामेणः क्षम्यतां रामेण न तु रामेणः रामेण हस्यते केन रामेण अत्र कर्म भवति वा न किमर्थं न भवति हस् इति अकर्मक धातुः अतः भावे प्रयोगे एव भावे प्रयोगे अथवा कर्तरि प्रयोगे कर्तरि तु भवत्येव धातुः कोऽपि भवतु सकर्मकः वा अकर्मकः वा कर्तरि भवति एव किन्तु भावे प्रयोगे तु अकर्मक धातोः विषये एव भवति अकर्मक धातोः कर्मणि प्रयोगः न भवति कर्म अभावात् रामेण अस्यते इति अत्र भावप्रयोगस्य उदाहरणम् अनन्तरं पूर्ववत् समः पूर्ववत् this sutra you will see in the next class so these two sutras is it clear yes anudatangatah atmanepadam and bhavakarmanoho saptami kim pratipadikam कर्मन् कर्मणि इति नकारान्त कर्म कर्मणि कर्माणि
भावकर्मणोः इति तो 7 क्षम्यतां 7-2 okay please check some mistake will be there 7-2 कर्मणोः okay it is भावकर्मणोः इतरेतर द्वन्द्व समासः भावः च कर्म च तयोः भावकर्मणोः इति सप्तमी द्विवचन विषय सप्तमी okay सप्तमी here in the sense of भावे प्रयोगे भाव प्रयोगे विषये कर्मणि प्रयोग विषये that is the meaning okay and note भावे प्रयोगे another thing I will tell you here it's maybe out of context see let's last one I'll complete it कर्मणि प्रयोगे प्रयोगः please see here this is also a compound Yes. कर्मणि is सप्तमी विभक्ति but सप्तमी विभक्ति here look न भवति it will not disappear vibhakti will be there in a compound karmani prayogah though we say karmani prayoge don't think it is karmani is saptami and prayoge is saptami no not like that karmani prayoga is one word one compound Oh, similarly Correct. bhave prayoga is one word it's all I was thinking like that, 2 words. no kartari prayoga also like that if that is so what about atmane chaturthi then pada this is chaturthi here chaturthi only but what happens that vibhakti similarly parasmai what is parasmai mai kasmai sarvasmai tasmai chaturthi Chaturthi. here pratyayasya lopah look na bhavati it's a special rule in compound parasmai pada so when we say parasmai padaya means not this, what the whole thing it is don't think parasmai is one word padaya not like that it's all the compound itself the vibhakti is there vibhakti which has not become look you know generally vibhakti will become look but these are special cases okay karmani Interesting. prayoga sorry It's very interesting. yeah karmani prayoga bhave prayogah atmane pada parasmai pada these are all special thing the sutras are there in compound samasa where the 2 words are there the first word the vibhakti will not become look will not become lopaha you understand like that lopaha will not disappear generally in a compound it will become lopaha like rameshwaraha when we say this example I have given already what are the 2 words here ramaha then Maheshwara. ishwar 2 words they join become one word so what will happen to visarga that visarga prathama vibhakti that goes away then only compounding is done right Yes. pratyaya Yes. will drop then R plus E become A. Like that, here the pratyaya will not drop here. Karmani, saptami vibhakti, pratyaya is there. But that pratyaya will not drop. Without dropping, compounding is done. Special case, that's why I said. Please note. Okay. Very interesting. Understand? Vachaspati? Very- Yes. Yeah. Okay, we'll stop here. So, bhava karmanoho. Om Purnamadah Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnameva Vashishyate Om Shanti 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 Harihi Om Shri Gurubhyo Namaha Harihi Om Dhanyavadaha Sharanji, Yes. tomorrow I will not be able to join for a class. I will have to travel for work. Okay. See you on Monday. Okay. Sorry, Tuesday. See you. So please go through whatever we have discussed so far. I'll send the notes. These notes I will send you. Yes, please. Okay. Think Thank about you. what I said. Yes. Tomorrow we have a mantra class. Yeah, we can have. I'm free. Okay. Good. Thank you. Bye. Yes. Dhanyavad. Bye.